चंद्रां प्रवासां साक्षरन्ते श्रियं लोके देवश्तां धारां पद्मिनीं शरणं प्रपद्ये लक्ष्मीर्वेश्वरां स्महे आदित्यवर्णीतं सूर्यजातं वनस्पतिस्थौ वृक्षोदबिम्बः तस्य वनानि वसान्तो मायान्तरायाश्रवाद्यालक्ष्मी उपैकुमारं देवसरकीर्तिष्कमविनाशः प्रातर्भूतोऽस्मिन् केतुबुद्धिं दधातमे शिष्टिवासां लक्ष्मीर्नाशयाम्यहम् अबोधिं बुद्धिं च सर्वाङ्गमदमेकः गन्धर्वाणां राजसां चतुष्टां गणेशनीम् ईश्वरीं सर्वभूतानां स्वानुभवप्रभवे श्रियं मनसक्ताममातोदिवाचसत्यमशीमहि पशूनां गोमन्यस्याः श्रीश्रीकांसः कर्तनेन यदा भूतां सम्भवकर्दमः श्रीं वासेवी कुले मातरं तत्त्वमालिनी आवस्थिजन्त सिद्धानि चिदेवं समेत्रिः देवीं मातरं श्रीं वासेवी कुले आर्द्रां पुष्करणीं पुष्पिङ्गणां वर्तमानिनीं चन्द्रां ब्रह्महीं लक्ष्मीं जातभेदपमादः आर्द्रां यत्र पूर्णां व्योमालिनीं सूर्यां ब्रह्महीं लक्ष्मीं जातभेदपमादः तां महाभागजातभेदो लक्ष्मीमर्वताधन्यप्राकारां राकां सुरञ्जनदत्तां रवयन्तीं पद्मे स्थितां पद्मवर्णां वाग्भोपक्वये श्रियं चन्द्रां प्रवासां साध्यन्तीं श्रियं लोके देवतां धारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्वेश्वरां पावने आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थौ वृक्षोदबिम्बः तस्य फलानि तपसानुबन्धो मायान्तरायाश्रभाग्यालक्ष्मी उपैपमां देवसरकीर्तिष्टमनिनाशः प्रातर्भूतोऽस्मिन् दास्यस्मिन् कीर्तमृत्युं दधातुमे शुद्धिभासां ज्येष्ठां लक्ष्मीर्नां श्रयाम्यहम् अबोधिबुद्धिं च सर्वान् निहतमेकः गन्धर्वाणां राजसां च पुष्टाङ्गरीशनीम् ईश्वरीं सर्वभूतानां स्वानुभवप्रभवे श्रियं ओम अचिर प्राचीन प्रेमरासुराजुरामुदपुरन्नदुष्टचितः श्री पराभवनां संवत्सरे दक्षिणायने ग्रीष्मऋतोः आषाढमासे शुभक्षे पाठ्यम्यां शुभभासे भृगुवासे सायंकाले शुभयोगे शुभकर्मविशेषे सिद्धिष्ठायां श्रीमान् धर्मपुरी दरबार नामनेस्यानां दाता धर्मपत्नी शान्तिरामनेस्याः कुमारितः धर्मपुरी सहितानाम्यां